सत्पुरुषाः परार्थघटकाः स्वार्थान् परित्यज्य ये सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये तेमीमानुषराक्षसाः परहितम् स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितम् ते के न जानीमहे प्रथमपङ्क्तौ सन्धिविभागः करणीयः नास्ति द्वितीयपङ्क्तौ सामान्याः तु परार्थम् उद्यमभृतः स्वार्थाविरोधेन ये ते अमी मानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। अस्मिन् सुभाषिते कविः जनान् त्रिविधान् करोति, जनानां विभागं करोति, वस्तुतः चतुर्धा। प्रथमं सः किं करोति, त्रिविधाः जनाः सन्ति इति वर्णनं करोति। के ते इति चेत् केचन सन्ति सत्पुरुषाः। तर्हि सत्पुरुषाः नाम के इति चेत् एते सत्पुरुषाः। के इति चेत् ये स्वार्थान् परित्यज्य परार्थघटकाः सन्ति। स्वस्य अर्थः स्वकीयलाभः किञ्चिदपि नास्ति, स्वकीयं लाभं परित्यज्य परोपकारमेव घटयन्ति, योजयन्ति, कुर्वन्ति। ये स्वार्थान् परित्यज्य अन्येषाम् उपकारं साधयन्ति एते सन्ति सत्पुरुषाः। ये स्वार्थान् परित्यज्य परार्थघटकाः, परार्थः परोपकारः, परोपकारं घटयन्ति नाम परोपकारं कुर्वन्ति, ते के इति चेत् सत्पुरुषाः। एते फस्ट् कैटेगरी उत्तमाः जनाः। अनन्तरमस्ति सामान्यास्तु परार्थम् उद्यमभृतः स्वार्थाविरोधेन ये। अन्ये केचन भवन्ति, ते परोपकारं कुर्वन्ति, न कुर्वन्ति इति न, किन्तु स्वार्थ अविरोधेन, स्वार्थस्य विरोधः न भवेत्, स्वस्य कष्टं न भवेत्, तथा किञ्चित् उपकारं कर्तुं शक्यते चेत् कुर्वन्ति। अहं सर्वदा एकम् उदाहरणं वदामि। भवान् गृहं प्रति गच्छन् अस्ति कार्यानेन, अन्यं नयतु इति वदामि चेत् तस्य गृहं मम गृहपार्श्वे एव अस्ति, अहं नयामि। एतद् स्वार्थं परित्यज्य न, यथा कथमपि अहं गच्छन्नेव अस्मि, मया सह नयामि, स्वार्थोऽपि नास्ति, तत्र उपकारः कल्पितः भवति। एतादृशाः ये सन्ति परार्थं स्वार्थाविरोधेन उद्यमभृतः। परार्थं नाम अन्यस्य निमित्तं, स्वार्थ अविरोधे, स्वार्थस्य विरोधः यथा न भवेत् तथा स्वार्थाविरोधेन ये उद्यमभृतः भवन्ति, कार्यकर्तारः भवन्ति, उद्यमभृतः, उद्यमं कुर्वन्ति, ते कीदृशाः इति चेत् सामान्याः मध्यमाः। मध्यमा इति शब्दः प्रयुक्तः नास्ति, सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये। द्विविधम् अभवत्। तृतीयविधजनाः सन्ति ये अमी मानुषराक्षसाः, परहितं स्वार्थाय निघ्नन्ति। अन्ये केचन सन्ति अन्येषां हितं नाशयन्ति। किमर्थमिति चेत् स्वार्थाय, स्वस्य प्रयोजनाय, स्वस्य लाभाय अन्यस्य हितं निघ्नन्ति, नाशयन्ति। हन्ति, हतः, घ्नन्ति, नीति उपसर्गः। ये स्वस्य स्वार्थस्य निमित्तं अन्येषां हितं नाशयन्ति, ते के इति चेत् मानुषराक्षसाः। अतः तेषां भर्तृहरिः नाम दत्तवान् अस्ति, एते मनुष्यरूपेण स्थिताः राक्षसाः। तो उत्तमाः स्वार्थं परित्यज्य परोपकारं कुर्वन्ति,
मध्यमाः स्वार्थ अविरोधेन यत् कर्तुं शक्यते तादृशं परोपकारं कुर्वन्ति। एते तृतीयपङ्क्तौ स्थिताः किं कुर्वन्ति इति चेत् स्वार्थाय परहितं निघ्नन्ति। अन्येपि सन्ति चतुर्थविधजनाः। ते के इति चेत् ये तु घ्नन्ति निरर्थकं परहितम्। अन्ये केचन भवन्ति, उदाहरणं वदामः, मार्गे मार्गदीपाः भवन्ति, एवमेव शिलाः क्षिपन्ति, नाशं कुर्वन्ति। किमर्थं? किं प्रयोजनं? स्वस्य कोऽपि लाभः नास्ति, निरर्थकं। प्रयोजनं विना परहितं ये निघ्नन्ति तेषां किं नाम करणीयं? कविः वदति ते के न जानीमहे। ते के इति अहं वक्तुमेव न शक्नोमि। इत्युक्ते मनुष्यराक्षसाः इतोपि दुष्टाः, तादृशमेकं सपरेट् नेम् करणीयं मम समीपे नास्ति। अतः सः वदन्नस्ति ये तु घ्नन्ति निरर्थकं परहितं ते के इति वयं, नाम लेखकः कविः अस्ति, कवयः वयं न जानीमहे, वयं न जानीमहे, वयं न जानीमः। एवं चतुर्विधाः जनाः भवन्ति। परार्थघटकाः नाम परार्थं ये घटयन्ति ते परार्थघटकाः। परार्थम् उद्यमभृतः, उद्यमं बिभर्ति इति उद्यमभृत्, उद्यमं करोति इत्यर्थः। उद्यमभृतः शब्दः स्वार्थस्य अविरोधेन। ते मी, अमी अस्ति खलु, अदस्य शब्दः, असौ अमु अमी बहुवचनम्, एते इत्यर्थः। मानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। प्रश्नः अस्ति वा? सर्वे शब्दाः ज्ञाताः वा? ज्ञाताः? पठामः एकवारम्। एते सत्पुरुषाः परार्थघटकाः, एते सत्पुरुषाः परार्थघटकाः, स्वार्थान् परित्यज्य ये, स्वार्थान् परित्यज्य ये, सामान्यास्तु परार्थमुद्यमभृतः, सामान्यास्तु परार्थमुद्यमभृतः, स्वार्थाविरोधेन ये, स्वार्थाविरोधेन ये, देवीमानुषराक्षसाः परहितं, देवीमानुषराक्षसाः परहितं, स्वार्थाय निघ्नन्ति ये, स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं, ये तु घ्नन्ति निरर्थकं परहितं, ते के न जानीमहे। ते के न जानीमहे। षष्ठं सुभाषितम्। प्रारभ्यते न खलु, प्रारभ्यते न खलु, विघ्नभयेन नीचैः, विघ्नभयेन नीचैः, प्रारभ्य विघ्ननिहता, प्रारभ्य विघ्ननिहता, विरमन्ति मध्याः, विरमन्ति मध्याः, विघ्नैर्मुहुर्मुहुरपि, विघ्नैर्मुहुर्मुहुरपि, प्रतिहन्यमानाः, प्रतिहन्यमानाः, प्रारब्धमुत्तमगुणा, प्रारब्धमुत्तमगुणा, न परित्यजन्ति, न परित्यजन्ति। पदविभागः। प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्ननिहताः विरमन्ति मध्याः। एक विसर्गसन्धिः अस्ति, विसर्गस्य लोपः जातः अस्ति। विघ्नैः मुहुः मुहुः अपि, विघ्नैः मुहुः मुहुः अपि प्रतिहन्यमानाः, प्रारब्धम् उत्तमगुणाः न परित्यजन्ति। एवं पदविभागः अस्ति। स्मरन्तु, पूर्वतनश्लोके एते सत्पुरुषाः, अनन्तरम् एते सामान्याः, अनन्तरं मानुषराक्षसाः, एवं वर्णनं कृतमस्ति। अस्मिन् श्लोके अधस्तात् उपरि गच्छति। प्रथमं नीचाः, अनन्तरं मध्यमाः, अनन्तरम् उत्तमाः इति वदति। मनुष्येषु त्रिधा भवन्ति, नीचाः, मध्यमाः, उत्तमाः। तत्र वदति तद् कार्यकरणविषये सः वदन्नस्ति। केचन नीचाः जनाः भवन्ति। नीचाः नाम अत्यन्तम् उत्साहिनः न, अतीव सामान्याः इत्यर्थः। ते
विघ्नभयेन नीचैः न प्रारभ्यते। किमपि कार्यम् आरब्धव्यम् इति मनसि भवति, किन्तु आरम्भं करोमि चेत् विघ्नः भवेत् इति भीत्या आरम्भमेव न कुर्वन्ति। परीक्षा इत्येव चिन्तयन्तु, तुरीयापरीक्षा स्वीकरणीया इति मनसि अस्ति, तुरीयापरीक्षा क्लास् गन्तुम् आरम्भं करोमि चेत् आगामि मासे अमेरिका गन्तव्यं भवति चेत् इत्यादि किमपि विघ्नः भवेत् इति भीत्या आरम्भमेव न कुर्वन्ति। ते नीचाः, इत्युक्ते नीचैः विघ्नभयेन न खलु प्रारभ्यते, प्रारम्भः एव न क्रियते। प्रारभ्य विघ्ननिहताः विरमन्ति मध्याः। मध्याः नाम मध्यमाः, मध्यमस्तरीयाः जनाः किं कुर्वन्ति इति चेत् प्रारम्भं कुर्वन्ति। प्रारभ्य प्रारम्भं कृत्वा अनन्तरं विघ्नेन निहताः भवन्ति चेत्, केनचित् विघ्नेन ताडिताः पीडिताः भवन्ति चेत् मध्ये विरमन्ति। कक्षां गच्छामः इति निर्णयं कुर्वन्ति, एकमासं गच्छन्ति, पुनः किञ्चित् क्लेशः भवति इति मध्ये परित्यजन्ति। एते मध्याः। मध्याः नाम मध्यमाः। ते प्रारभ्य विघ्ननिहताः भूत्वा, विघ्नेन ताडिताः भूत्वा मध्ये विरमन्ति, अग्रे न गच्छन्ति। किन्तु सत्पुरुषाः के इति सन्ति, उत्तमगुणाः जनाः ये सन्ति, ते विघ्नैः मुहुः प्रतिहन्यमानाः अपि, विघ्नैः मुहुः प्रतिहन्यमानाः अपि। उपरि अस्ति भगिनि, उपरि अस्ति भगिनि, उपरि भगिनी अपि उपरि एव अस्ति। विघ्नैः मुहुः प्रतिहन्यमानाः अपि। विघ्नाः पुनः पुनः आगत्य पीडां यच्छन्ति। एका पीडा न, एका पीडा अभवत्, पुनः द्वितीया पीडा अभवत्, तृतीया पीडा अभवत्। विघ्नैः पुनः पुनः मुहुः, तस्मिन् अर्थे अन्यः शब्दः पुनः पुनः। विघ्नैः पुनः पुनः प्रतिहन्यमानाः सन्ति चेदपि, पीड्यमानाः सन्ति चेदपि उत्तमगुणाः जनाः ये सन्ति, येषां गुणाः उत्तमाः सन्ति, उत्तमगुणाः जनाः ये सन्ति, ते प्रारब्धं कार्यं न परित्यजन्ति। किमपि कार्यम् आरब्धं चेत् अन्तपर्यन्तमपि तद् कार्यं नयन्ति एव, न परित्यजन्ति। अन्वयं वदामि पुनः एकवारं। नीचैः विघ्नभयेन न प्रारभ्यते खलु। कार्यम् इति अध्याहारः करणीयः। किमपि कार्यं नीचैः विघ्नभयेन न प्रारभ्यते खलु इति पादपूर्णार्थं युक्तम्। मध्याः प्रारभ्य विघ्ननिहताः सन्तः इति स्थापनीयम्, इट्ಕೊಳ್ಬೇಕು ಬೇಕಿದ್ರೆ। ते विरमन्ति, मध्ये विरामं यच्छन्ति, न कुर्वन्ति, अग्रे विरमन्ति। किन्तु उत्तमगुणाः, अन्तिमपङ्क्तौ अस्ति किल, उत्तमगुणाः विघ्नैः मुहुः प्रतिहन्यमानाः अपि, विघ्नैः पुनः पुनः पीड्यमानाः अपि प्रारब्धं न परित्यजन्ति। प्रारब्धं कार्यं तु सर्वथा न परित्यजन्ति। अर्थः ज्ञातो वा? मनुष्याणां त्रैविध्यम् अत्रापि वर्णितमस्ति। नीचाः जनाः, मध्याः नाम मध्यमाः जनाः, अनन्तरम् उत्तमगुणाः जनाः। उत्तमगुणाः जनाः विघ्नैः मुहुः प्रतिहन्यमानाः अपि प्रारब्धं न परित्यजन्ति। उत्तमगुणाः नाम येषां गुणाः उत्तमाः सन्ति तादृशाः सत्पुरुषाः इत्यर्थः। उत्तमगुणाः प्रारब्धं कार्यं न परित्यजन्ति। सर्वे शब्दाः ज्ञाताः वा? पीड्यमानाः, ताड्यमानाः, विघ्नाः आगत्य पुनः पुनः तान् ताडयन्ति चेदपि, पीडयन्ति चेदपि ते कार्यं न परित्यजन्ति।
अनेकाः पीडाः भवन्ति चेदपि कार्यं न परित्यजन्ति, अन्तपर्यन्तं कुर्वन्ति एव। सर्वेषां शब्दानाम् अर्थः ज्ञातः वा? तात्पर्यम् एतदेव। पुनः तात्पर्यम् इति न वदामि, अहं पुनः तात्पर्यं न लेखयामि। इदानीं यद्वदामि तदेव भवद्भिः श्रोतव्यम्, आवश्यकं चेत् मध्ये मध्ये लघु लघु वाक्यमपि लेखनीयं। ज्ञातम् अभवत् वा?